जय श्री राधे।
over. हरि ओम महास्वसिन इंद्रो वृद सर्वा स्वसिन पोखा विश्व वेदा स्वसिन साक्षो अरिष्ट देवी स्वसिन बृहस्पतिर्दधातु मृगस्वामरुतः वृष्णिमातरः सुभाञ्जावानो विगते गुजमयः अग्निर्जिवा मनवः सूरचक्षस विश्वेनो देवा अवसागमनिः भद्रं जरणेभिः शृणुयाम देवा मदरं पश्चिमा च गिर्यजतराः स्थिरैरङ्गे तुष्टुवाक्पुंसस्तनो विर्वसे महि देवहितं जदायुः सदमिन्नो शरदो अन्ति देवा जतरानश्चग्राजरसं तनूनाम् पुत्रासो जतरपितरो भवन्ति मानो मदियारिहृगता युर्गन्तोः आदित्रिधोरादितिरङ्गरिक्षमदितिर्माता सपिता स पुत्रः विश्वै देवा आदितिः पञ्च जना आदित्रिजातमदितिर्जनिद्वाम्ना द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवे शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेदे ॐ शान्तिः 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 सुशान्तिर्भवतु यथावत रख देंगे। ओम नमोस्तुते व्यास विशाल बुद्धे फुल्लारविंद यत पात्र नेत्र ये न